Hare Krishnan devotees, today we are going to celebrate Gaur Purnima festival. Shri Shri Radha Vrindavan Bihari Lal ki Shri Gauranga Mahaprabhu ki Come on, everyone, sing together. Krishna, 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 Hare Hare, Hare Rama, Hare Rama, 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 Hare Hare.
Hare Krishna devotees. Now the Abhishekam is going to start and we'll recite Sri Brahma Samhita. You can open in your mobile phones Sri Brahma Samhita and you can recite the shloka along with me. There will be no repetition. I'll chant the mantras and you can also recite along with me. So the shloka which we are reading during the Abhishekam is Sri Brahma Samhita. Hare Krishna. Brahma Samhita, as the name suggests, these are the prayers or compilation which is done by Lord Brahma himself. When did Brahmaji do this? When Lord Brahma realized the constitutional position of himself, and then when he came to know the position of Sri Krishna, that Krishna is the source of everything and Krishna is the supreme personality of Godhead. After analyzing or after realizing the position and features of Krishna, Lord Brahma compiles the following verses which is called as Brahma Samhita. So these verses describe the glories of Sri Krishna himself, beginning with his form, where does he stay, who are his associates in the Goloka and everything. So we'll recite the Brahma Samhita now. ईश्वर परमा कृष्ण सच्चिदानंद विग्रह अनादिरादिर् गोविंद सर्वकारण कारणं चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षावृतेषु सुरभीर विपालयन्तं लक्ष्मी सहस्रशत संभ्रम सेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि वेणुं त्वनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीय विशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभुवनललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमधुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि अन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवाना सोऽप्यस्ति यत्प्रपदसिम्यविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यश्शक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः सुप्तैर्यमेव निगमप्रथितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं मेन तिष्ठन्
नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सु यप्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधाम सुतेषु तेषु ते प्रभावनि च या विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतुः यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुत्समानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यकारणार्णवजले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्त्रिलोमविलजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथा स्म सकलेषु निलेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणामसमये सदगणाधिराज विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्थतात्ममनसीति जगयत्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तमुरमूर्तिरशेषतेजा यस्याज्ञया भ्रमति संहृतकालचक्रो गोविन्दमादिपुरुषं भजामि धर्मोतपापनिचयश्रुतयस्तपांसि ब्रह्मादिकीटपदगावदयश्च जीवा यद्गत्र मात्रविभवः प्रकटप्रभाव गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमधवेन्द्रमहोस्वकर्म बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किञ्चित् भक्तिभाजान् गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ता कान्ता परमपुरुषा कल्पवृक्षा
स्वागतम् कथागानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योति परमपि तदा स्वाद्यमपि च स यत्र क्षीराब्धिः शवति सुरभिभ्यश्च सुमहान् निमेषाधाख्योपाव्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहं युतो लोकमिति यम् विदन्तस्ते सन्तः क्षितिविरलचारा कतिपये। श्री श्री ब्रह्म संहिता की हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा हरे एवरीवन से हरे कृष्णा की जय। Hare Krishna devotees, please look up Gai Gaura Madhur Sware. The bhajan's name is Gai Gaura Madhur Sware. Gai Gaura Madhur Sware. Gai Gaura Madhur Sware. GAYGORA MADHUR Sware.
सदा हरी बोले जागो
Krishna
flower. You can also offer flower, will give you, individually you can offer flower to that Rakshas. We were thinking, make everybody do milk abhishek, we'll go up to 12 o'clock. So we thought we will give flowers for everyone, so everyone can offer. Hare Krishna devotees, at the end of the Abhishekam, every one of you can also offer. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Come on, everyone, stand slowly. Hare Krishna, Hare Krishna, Krishna Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna. To be continued in part 2.